ब्रह्मांड नायकुनि ब्रह्मोत्सवम् बहुरूप धारुणि की ब्रह्मोत्सवम् साम संतानः इत्युक्तस्येक्षाध्यायः सह नौ यशः सह नौ ब्रह्मवर्चसम् अथातः संहिता उपनिषदम् व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् आमः संहिता इत्याचक्षते अथाधिलोकम् पृथिवीपूर्वरूपम् यौरुत्तररूपम् आकाशः सन्धिः वायुः सन्धानम् इत्यधिलोकम् अथाधिज्योतिषम् अग्निपूर्वरूपम् आदित्योत्तररूपम् आपः सन्धिः वैद्युतः सन्धानम् इत्यधिज्योतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्देवासुत्तररूपम् विद्या सन्धिः प्रवचनकम् सन्धानम् इत्यधिविद्यम् अथाधिप्रजम् पादपूर्वरूपम् पितोत्तररूपम् प्रजा सन्धिः प्रजननकम् सन्धानम् इत्यधिप्रजम् अथाध्यात्मम् अधराहनः पूर्वरूपम् उत्तराहनः